द्वितीय स्कंदः अथ सप्तमोऽध्यायः फ्रॉम श्लोका 46। ते वै विदन्त्यतितरन्ति च देवमाया। ते वै विदन्त्यतितरन्ति च देवमाया। ते वै विदन्त्यतितरन्ति च देवमाया। स्त्रीशूद्रहूणशबरा अपि पापजीवाः। स्त्रीशूद्रहूणशपरा विपापजीवाः। स्त्रीशूद्रहूणशबरापि पापजीवाः। यद्यद्भुतक्रमपरायणशीलशिक्षाः। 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 तिर्यग्जना अपि किमु श्रुतधारणाये। स्थिर्यक्जनाः किमु सुदधारणाये। स्थिर्यक्जनाः किमु सुदधारणाये। ते वै विदन्त्यतितरन्ति च देवमाया। श्रीशूद्रहूणशबरापि पापजीवाः। यद्यद्भुतक्रमपरायणशीलशिक्षाः। स्थिर्यक्जनाः अपि किमु सुदधारणाये। शश्वत्प्रशान्तमभयं प्रतिबोधमात्रम्। शुद्धं समं सदसतः परमात्मतत्त्वम्। शब्दो न यत्र पुरुकारकवान् क्रियार्थः। माया परेत्यभुमुखे च विलज्जमाना। तद्वै पदं भगवतः परमस्य पुंसः। तत्त्वै पदं भगवतः परमस्य पुंसः। तत्त्वै पदं भगवतः परमस्य पुंसः। ब्रह्मेति यद्विदुरजस्रसुखं विशोकम्। ब्रह्मेति यद्विदुरजस्य सुखं विशोकम्। ब्रह्मेति यद्विदुरजस्य सुखं विशोकम्। तन्द्र्यन्नियम्य यतयो यमः कर्तहेतिम्। संयं नियम्य यदयो यमकर्तदेतिम्। तद्र्यन्नियम्य यतयो यमकर्तहेतिम्। सत्र्यं यदयो यमकर्तहेतिम्। सत्र्यं यदयो यमकर्तहेतिम्। जह्युस्वराडिव निपानखनित्रमिन्द्रः। जग्युक्स्वराडिपनिप अनकनित्रमित्रः। जह्युस्वराडिव निपानखनित्रमिन्द्रः। जग्युक्स्वराडिव निपानकनित्रमित्रः। जग्युक्स्वराडिव निपानकनित्रमिन्द्रः। तत्त्वै पदं भगवतः परमस्य पुंसः। ब्रह्मेदि यद्विदुरजस्रसुखं विशोकम्। सत्यं नियम्य यदयो यमकर्तहेतुम्। जग्युक्स्वराडिव निपानकनिद्रमिन्द्रः। तश्रेयसामपि विभुर्भगवान् यतोऽस्य।
स्वभावविहितस्य सतः प्रसिद्धिः देहे स्वधातु विगमेनु विशीर्यमाणे योमेव तत्र पुरुषः न विशीर्यते जः सोऽयं ते विहितस्तात् भगवान् विश्वभावनः सोऽयं ते विहितस्ताद् भगवान् विश्वभावनः सोऽयं ते विहितस्ताद् भगवान् विश्वभावनः समासेन हरेर्नान्यत् अन्यस्मात् सदसच्चयत् समासेन हरेर्नान्यत् अस्यस्मात् अन्यस्मात् सदसच्चयते समासेन हरेर्नान्यत् अन्यस्मात् सदसच्चयते सोऽयं ते विहितस्ताद् भगवान् विश्वभावनः समासेन हरेर्नान्यत् अन्यस्मात् सदसच्चयते इदं भागवतं नाम यन्मे भगवतोदितम् संग्रहोऽयं विभूतीनां त्वमेतद्विपुलीकुरु यथा हरौ भगवती नृणां भक्तिर्भविष्यति यथा हरौ भगवती नृणां भक्तिर्भविष्यति यथा हरौ भगवती नृणां भक्तिर्भविष्यति सर्वात्मनि अखिलाधारे इति संकल्प्य वर्णय सर्वात्मनि अखिलाधारे इति संकल्प्य वर्णय सर्वात्मन्य अखिलाधारे सर्वात्मनि अखिलाधारे सर्वात्मनि अखिलाधारे इति संकल्प्य वर्णय सर्वात्मनि अखिलाधारे इति संकल्प्य वर्णय यथा हरौ भगवती नृणां भक्तिर्भविष्यति सर्वात्मनि अखिलाधारे इति संकल्प्य वर्णय मायां वर्णयतो मुष्य ईश्वरस्यानुमोदतः चिन्वतः श्रद्धया नित्यं माययात्मानमुह्यति